कृष्णुष्वपाजः प्रसीतिं न पृथ्वीं याहि राजेव अम्वानैभेन त्रश्वीमनु प्रसीतिं द्रुणानो अस्ता असि विद्यं रक्षसः तपिष्ठैः तव भ्रमास आशुया पतन्त्यनु स्पृष्ट्रष्टाशोषुचानः तपुंष्यग्ने जुह्वापतङ्गान् सन्दितो विसृज विश्वगुल्काः प्रतिस्पशो विसृज तूर्णितमो भवापायुर्विशो अस्यादब्धः यो नादूरे अघशंसो यो अन्त्यग्ने माकिष्ठे व्यतिरादधर्षि उदग्ने तिष्ठ प्रत्यातनुष्व न्यमित्रान् ओषुतात तिग्महेते यो नो अरातिं समिधान चक्रे नीचातं धक्ष्यत् सं न शुष्कम् ऊर्ध्वो भव प्रतिविद्यादि अस्मत्ताविः कृष्णुष्व देव्यान् यज्ञे हविस्थिरा तनुहि यातु जूनाम् जामिमजामिं प्रमृणीः शत्रून् अग्निष्ट्वा तेजसा साधयामि कृष्णुष्वपाजः प्रसीतिं न पृथ्वीं याहि राजेव अम्वानैभेन त्रश्वीमनु प्रसीतिं द्रुणानो अस्ता असि विद्यं रक्षसः तपिष्ठैः तव भ्रमास आशुया पतन्त्यनु स्पृष्ट्रष्टाशोषुचानः तपुंष्यग्ने जुह्वापतङ्गान् सन्दितो विसृज विश्वगुल्काः प्रतिस्पशो विसृज तूर्णितमो भवापायुर्विशो अस्यादब्धः यो नादूरे अघशंसो यो अन्त्यग्ने माकिष्ठे व्यतिरादधर्षि उदग्ने तिष्ठ प्रत्यातनुष्व न्यमित्रान् ओषुतात तिग्महेते यो नो अरातिं समिधान चक्रे नीचातं धक्ष्यत् सं न शुष्कम् ऊर्ध्वो भव प्रतिविद्यादि अस्मत्ताविः कृष्णुष्व देव्यान् यज्ञे हविस्थिरा तनुहि यातु जूनाम् जामिमजामिं प्रमृणीः शत्रून् अग्निष्ट्वा तेजसा साधयामि।